सर्वेभ्यः अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। तत्र उपपदसमासः इति विषयः अस्ति। उपपदम् अतिङ् इति सूत्रेण उपपदसमासः जायते इति वयं जानीमः। उपपदसमासे तु पूर्वपदम् उपपदसंज्ञकं सुबन्तम्, उत्तरपदं कृदन्तप्रातिपदिकम्। तत्र कृदन्तप्रातिपदिकम् इति यदा वयं वदामः, धातुः भवति, धातुतः कश्चन कृत् प्रत्ययः विधीयते। उपपदं धातुतः कश्चन कृत् प्रत्ययः विधीयते, एतादृशसमासः उपपदसमासः इति वयं वदामः। तर्हि केन सूत्रेण कृत् प्रत्ययः विधीयते इति अस्माभिः ज्ञातव्यं। तत्तु तृतीय अध्याये एव कृत् प्रत्ययस्य विधानं भवति। तर्हि इदानीम् उपपदसमासस्य ज्ञानार्थं कृदधिकारस्य ज्ञानम् अपेक्षितमस्ति। तर्हि किम् उपपदम् आश्रित्य कः प्रत्ययः, कः कृत् प्रत्ययः भवति इति अस्माभिः ज्ञेयम्। तस्य अध्ययनार्थं तृतीय अध्याये यत्र यत्र उपपदसंज्ञाम् आधारीकृत्य धातुतः कृत् प्रत्ययाः विधीयन्ते तेषां ज्ञानम् अपेक्षितमस्ति। तत्र गतवर्गे अस्माभिः एकं सूत्रं दृष्टमासीत्। पुनः एकवारं दृष्ट्वा अग्रे गच्छामः। वदः सुपि क्यप् इति सूत्रं। तर्हि सरला भगिनी पठित्वा एकवारं प्रतिपादयति अत्र किमस्ति? भगिनी अहं बहिः अस्मि। ओ एवं वा, अस्तु। तर्हि लक्ष्मी भगिनी करोतु। लक्ष्मी भगिनी करोतु। आं भगिनि, प्रयत्नं करिष्यामि। सूत्रमस्ति वदः सुपि क्यप् च। सूत्रार्थः अस्ति अनुपसर्गः इति वर्तते। वदेर्धातोः सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः भवति। चकारात् च, चकारात् यत् च। सूत्रे विद्यमानस्य च शब्दस्य प्रभावेन क्यप् प्रत्ययेन सह यत् प्रत्ययः अपि विकल्पेन भवति। ब्रह्मोद्यं, ब्रह्मवद्यं, the speaking, reciting or discussing of Brahman. Satyodhyam, Satyavadyam, the speaking of the truth. धातुः वद इति अस्ति। प्रत्ययः क्यप् अथवा यत्, विशेषः उपपदे सुपि अनुपसर्गे। तर्हि सूत्रम् अस्ति तृतीयाध्यायस्य प्रथमपादे षडाधिक-एकशततमं सूत्रमस्ति। किमस्ति? वदः सुपि क्यप् च इति। तर्हि विधानमस्ति क्यप् अथवा यत् प्रत्ययस्य विधानं। कदा भवति इति चेत् वद् धातोः अनन्तरं, न वद् धातोः अनन्तरं नास्ति, अत्र किमस्ति? उपपदे सुपि अनुपसर्गे इति। तर्हि सुप् प्रत्ययः उपपद, यदा उपपदसंज्ञकः सुप्रत्ययः अनुपसर्गः अपि यदा भवति तदा सुप्रत्ययः न, सुप्रत्ययः न, सुबन्तं, सुबन्ते, क्षम्यतां, सुबन्ते उपपदे अनुपसर्गे क्यप् प्रत्ययः भवति। तर्हि उपपदसंज्ञकस्य, सुबन्त उपपदसंज्ञकस्य यदा अनुपसर्गः यदा भवति तदा क्यप् प्रत्ययः विधीयते, क्यप् अथवा ण्यत् प्रत्ययः विधीयते इति सूत्रार्थः अस्ति। इदानीं तर्हि ब्रह्म अनुपसर्गे इत्युक्ते किम्? उपसर्गः नास्ति इति। उपसर्गः नास्ति, न उपसर्गः अनुपसर्गः इति। सुबन्तम् उपपदं, परन्तु उपसर्गः नास्ति। उपसर्गः अपि सुबन्तम् इत्युक्ते, सुबन्तम् इत्युक्ते यत्किमपि सुबन्तम्, उपसर्गः अपि तत्र अन्तर्भूतः वर्तते। तर्हि उपसर्गं विहाय अन्यत् किञ्चित् सुबन्तम्, यत् उपपदसंज्ञकः अस्ति। तदा उपपदसंज्ञा भवति। तस्य उपपदसंज्ञा अस्ति एव, यतोहि सुपि इति सप्तम्यन्तम् अस्ति खलु अस्मिन् सूत्रे।
वदः सुपि क्यप्च सुपि इति सप्तम्यन्तं वर्तते इति कृत्वा तत्रोपपदं सप्तमीस्थम् इत्यनेन सूत्रेण अस्माभिः ज्ञायते यत् सुपि इत्यस्य उपपदसंज्ञा अस्ति। अतः यत्किञ्चित् सुबन्तम् उपसर्गं विहाय यत्किञ्चित् सुबन्तं तदेव उपपदसंज्ञकम् अपि अस्ति। कथं जानीमः उपपदसंज्ञकम् अस्ति? यतोहि वदः सुपि क्यप्च इति सूत्रे सुपि इति पदं सप्तम्यन्तं पदं। तत्रोपपदं सप्तमीस्थम् इत्यनेन किम् उक्तमस्ति? तृतीयाध्याये धात्वधिकारे 3191 इति आरभ्य धात्वधिकारे यत्किमपि सूत्रं यस्मिन्नपि सूत्रे सप्तम्यन्तं पदं वर्तते तस्य उपपदसंज्ञा भवति इति सूत्रार्थः खलु। तादृश उपपदसंज्ञकं पदं वर्तते चेत् एव धातुतः कृत् प्रत्ययस्य विधानं भवति। अत्र उपपदं किम् इति चेत् सुबन्तम्। सुबन्तमस्ति। आम्, तर्हि अत्र उदाहरणं स्वीकुर्मः चेत् ब्रह्म अथवा सत्य इति सुबन्तमस्ति। सः उपपदसंज्ञकः अस्ति, अनुपसर्गः अपि अस्ति इति कारणात् तस्मात् यदा वद् धातुः भवति तस्य अनन्तरं क्यप् अथवा यत् प्रत्ययः विधीयते। च इत्यनेन अत्र यत् प्रत्ययस्यापि विकल्पेन भवति इति अत्र उच्यते सूत्रार्थे एव। तावदेव। तर्हि अत्र ब्रह्म अथवा सत्य इति किम् उपपदसंज्ञकः अस्ति, सुबन्तमपि अस्ति, अनुपसर्गः च। तादृशशब्दस्य अनन्तरं वद् इति इदानीम् अस्ति, वद् धातुः, तस्मात् क्यप् यत् विधीयते इति सूत्रार्थः। सुपि इति सप्तम्यन्तमस्ति इति कृत्वा इदानीं उपपदसंज्ञकः भवति। तत्र उपपदं किमस्ति? तत्र उपपदं सप्तमीस्थम् इति सप्तमीस्थम् इति सूत्रेण तावत् अवगतवती। समीचीनं। तर्हि अत्र सुपि इत्यनेन सुप्रत्ययः इत्यर्थः नास्ति। प्रत्ययग्रहणे तदन्तग्राह्यः इत्यनेन सुपि इत्यनेन सुबन्तम् इत्यर्थः। आम् आम्, क्षम्यताम्। नास्ति चिन्ता। तर्हि सुपि इत्यनेन सुबन्तम् इत्यर्थः। तर्हि सूत्रं दृष्ट्वा सुपि इति पदं सप्तम्यन्तं पदं वर्तते सूत्रे, अतः सप्तम्यन्तं पदम् इदं सूत्रं धात्वधिकारे अस्ति, 3191 इत्यस्य अनन्तरम् अस्ति। अतः अस्मिन् सूत्रे यत् पदं सप्तम्यन्तं पदं तस्य उपपदसंज्ञा भवति। अत्र सुपि इति पदं सप्तम्यन्तं पदं। सुपि इत्युक्ते सुप्रत्ययः इति न, सुबन्तम् इत्यर्थः। यस्य अन्ते सुप्रत्ययः वर्तते सुबन्तं, तर्हि सुबन्तस्य सुपि इत्यनेन सुबन्तस्य उपपदसंज्ञा भवति। तत्रोपपदं सप्तमीस्थम् इति सूत्रेण। पूर्वस्मात् सूत्रात् अनुपसर्गः इत्यपि अनुवर्तते। अनुपसर्गः इति अनुपसर्गे सुपि अनुपसर्गे इति विशेषणं भवति सुपि इत्यस्य। तर्हि तादृशसुबन्तं यद् उपसर्गः नास्ति, उपसर्गं विहाय अन्यत् किञ्चित् सुबन्तम् उपपदरूपेण विद्यते चेत् धातुतः वद् धातुतः क्यप् प्रत्ययः भवति, विकल्पेन यत् प्रत्ययः अपि भवति। अतः अत्र यत्किमपि सुबन्तं वयम् उपपदरूपेण स्वीकर्तुं शक्यते वा इति चेत् तथा नास्ति। अत्र वस्तुतः शिष्टप्रयोगः एव प्रमाणम्। अत्र ब्रह्मोद्यं ब्रह्मवद्यम् इति उदाहरणं दत्तमस्ति, सत्योद्यं सत्यवद्यम् इति उदाहरणम्। इतोपि उदाहरणानि सन्ति वा इति चेत् शिष्टप्रयोगः अस्ति चेत् भवितुमर्हति। व्याख्यानेषु 4 उदाहरणानि दत्तानि, अन्यत्रापि भवति वा इति कोशे वयं द्रष्टुं शक्नुमः। अस्तु, इदम् अवगतं वा सूत्रार्थः? सर्वैः सूत्रार्थः अवगतः वा? अस्तु, तर्हि अग्रे गच्छामः। धन्यवादः भगिनी। अस्तु, तर्हि इदानीम् अग्रे गच्छामः। तर्हि वंशी भगिनी भवती एव पठतु अग्रिमं सूत्रम्। अस्तु भगिनि, पठामि।
भुवो भावे सूत्रमस्ति तृतीयाध्याये प्रथमपादे सप्ताधिक एकशततमं सूत्रमस्ति। सुबन्ते उपपदे अनुपसर्गे भावे भावार्थे इति उक्तम् अस्तु। भूधातोः क्यप् प्रत्ययः भवति। ब्रह्मभूयं गतः, ब्रह्मत्वं गतः, अटैन् द स्टेट् आफ् ब्रह्मन्। देवभूयं गतः, देवत्वं गतः, अटैन् द स्टेट् आफ् अ देवा। धातुः भू अस्ति, प्रत्ययः क्यप् अस्ति, विशेषः उपपदे सुपि अनुपसर्गे। उदाहरणानि सन्ति। ब्रह्मभूयं गतः, ब्रह्मत्वं गतः, देवभूयं गतः, देवत्वं गतः। अस्तु, अग्रिमं सूत्रमस्ति भुवः भावे इति अस्ति। भुवः भावे तत्र सुबन्ते उपपदे अनुपसर्गे भावे भावार्थे इति उक्तम्। भुवः इत्यनेन तत्र भू धातोः विवक्षितः अस्ति। अत्र भावे इत्युक्ते भावार्थे इति परन्तु तत्र कथं जानीमः भावार्थे इति अस्तु संशयः अस्ति, पश्यामः। अनुपसर्गे इति पूर्वसूत्रात् प्रायः अनुवृत्त्या आगच्छति। अनुपसर्गे उपसर्गः नास्ति, 22 उपसर्गाः सन्ति। तेषां विहाय न तान् विहाय अन्ये सुबन्तपदानि भवितुम् अर्हति। परन्तु तत्रोपपदं सप्तमीस्थम् इति सूत्रेण यत् सप्तम्यन्तं पदम् अस्ति, भावय इति यत् सप्तम्यन्तं पदं न, तत् भावार्थे भावे इति सप्तम्यन्तं पदम् अस्ति। अतः तत्र यः सुबन्तं भावार्थे अस्ति, सुबन्तं भवेत्, उपपदं भवेत्, भूधातोः योगः भवेत्, तस्मात् क्यप् प्रत्ययः भवति इति मया अवगतम्। उदाहरणमस्ति ब्रह्मभूयं गतः। अत्र उपपदं किम् अस्ति? उपपदं सुबन्तं भवेत्, अपि च भावार्थे भवेत् इति अस्ति वा भगिनि? तत्र न, अत्र भावार्थे भवेत् इति विषयसप्तमी अस्ति। भावे इति विषयसप्तमी, अत्र उपपदं नास्ति। अत्र उपपदम् अस्ति, पूर्वस्मात् सूत्रात् सुपि इति अनुवर्तते, अनुपसर्गे इत्यपि अनुवर्तते। एवं वा? अस्तु अस्तु अस्तु, तर्हि सुपि अस्तु, समीचीनं। तर्हि मया सम्पूर्णरीत्या मया अत्र सर्वं न लिखितं। सुबन्ते उपपदे अनुपसर्गे इति उक्तं, तर्हि पूर्वस्मात् सूत्रात् आयाति इति अवगन्तुं शक्यते। भावे इत्युक्ते भावार्थे। अत्र तत्र ब्रह्मभावः भवेत् वा? यत् उदाहरणे तत्र ब्रह्मभूयं गतः इति उदाहरणं दत्तम्, अतः तत्र ब्रह्मत्वम् अस्तु, भावः ब्रह्मत्वम् इति भावः। ब्रह्मभूयम् इत्युक्ते ब्रह्मत्वम् इति अर्थः। देवभूयं गतः इति देवत्वम् इति भावः अस्ति, भावार्थे अस्ति। अतः तत्र भावार्थे यत् सुबन्तं विवक्षितं भूधातुतः यदा भवति क्यप् प्रत्ययः भवति, अतः तत्र ब्रह्मभूयम् इति रूपं सिद्धम्। ब्रह्मभूयं गतः इति तु उदाहरणं ब्रह्मभूयोगः क्यप्। तत्र ब्रह्मभूयम् इति कथं लब्धं? तत्र क्यप् प्रत्ययः वर्तते, तर्हि भूयम् इति कथं भवति? तत्र चिन्तनं करोतु। अस्तु, भूयं कथं? भूयोगः क्यप् भवति किल? क्यप् इति कित् अस्ति, अतः तत्र गुणः न भवति। ककारः अपगच्छति, लशक्वतद्धिते पकारः अपि अस्ति। क्यप् इति कित् भवति, अतः गुणनिषेधः भवति, तत् अवगन्तव्यं। परन्तु पकारः अपि अस्ति किल भगिनि? पकारः अपि अस्ति, तर्हि कथं भवति? कित् अपि भवति, पित् अपि भवति किल? अत्र पकारस्य किं महत्त्वम्? अत्र क्यप् इति प्रत्ययः कीदृशप्रत्ययः? कृदन्तप्रत्ययः अस्ति किल?
न कृन्तप्रत्ययः कित् प्रत्ययः सार्वधातुकप्रत्ययः किञ्चित् सार्वधातुकं तिंशित् सार्वधातुकम् आर्धातुकं शेषः सत्यं क्यपप्रत्ययः आर्धधातुकप्रत्ययः मम दोषः अस्ति अस्तु आर्धधातुकप्रत्ययेषु पित्वम् इति महत्यं नास्ति झटिति तत्र पित्वम् इति दृष्ट्वा सार्वधातुकप्रत्ययः इति मनसि आगच्छति क्षम्यतां भगिनि अस्तु अतः तत्र कित्वं भवति भूयोगः य इति भवति भूय इति भवति तस्मात् सुबुत्पत्तिः भवति प्रायः तत्र भूयम् इति द्वितीया विभक्तिः भवति भूयम् इति भवति इति चिन्तयामि समीचीनं भगिनि भावार्थे अस्ति इति कृत्वा नपुंसकलिङ्गे प्रयुक्तं ब्रह्मभूयं भावार्थे अस्ति नपुंसकलिङ्गे ब्रह्मभूयम् इति नपुंसकलिङ्गे अस्तु अस्तु ब्रह्मभूयं गतः इत्युक्ते अत्र प्राप्तम् इति अर्थः ब्रह्मभूयं गतः इत्यनेन ब्रह्मभूयं प्राप्तः इति अर्थः कश्चन पुरुषः ब्रह्मभूयं ब्रह्मत्वं प्राप्तः इति अर्थः अस्तु अस्तु समीचीनं किम् अस्ति लक्ष्मी भगिनी प्रश्नः अस्ति वा आं भगिनि अत्र भुवो भावे इति सूत्रे भावे इति पदम् इदानीं सप्तम्यन्तं पदमस्ति तर्हि विषयसप्तमी इति उक्तवती तर्हि कथं निगमनं कुर्मः इदानीं किम् अनुवृत्तिसहितसूत्रे सुबन्ते उपपदे अनुपसर्गे इति स्वीकृत्य तस्य उपपदसंज्ञा प्राप्नोति इति वक्तुं शक्यते वा आम् इत्युक्ते अत्र भावे इत्युक्ते तत्र भावे इति पदम् उपपदरूपेण वर्तते इति न अर्थः खलु इत्युक्ते भावे इति उपपदरूपेण वर्तते तस्मात् भावभूयम् इति विवक्षा नास्ति अत्र सूत्रे भावभूयम् इति साधनीयम् इति विवक्षा नास्ति अत्र लक्ष्यमस्ति ब्रह्मभूयम् इति शब्दस्य निष्पादनं तर्हि भावे इत्यनेन भावार्थे इत्यर्थः भावे इत्यनेन भावार्थे इत्यर्थः अतः भावे इति पदम् उपपदं नास्ति तर्हि उपपदं किम् अस्ति इति चेत् उपपदं तु पूर्वस्मात् सूत्रात् अनुवर्तनम् अनुपसर्गे शुपि इति स्वीकर्तव्यम् कथं जानीमः इति चेत् वदतु भगिनि न इत्युक्ते कथं जानीमः इत्युक्ते यदा क्लेशः अस्ति तदानीं व्याख्यानमेव शरणं व्याख्यानतः विशेषप्रतिपत्तिः इति इदानीं भावे इति उपपदम् अस्ति वा इति यदा प्रश्नः अस्ति तदानीं व्याख्यानं पश्यामः परन्तु वयम् अवगच्छामः सामान्यतया भावे इत्युक्ते भावार्थे इति अथवा भावार्थे यत् पदं प्रयुक्तं तस्य उपपदसंज्ञा इति अपि इदानीं ब्रह्म इति भावार्थे प्रयुक्तम् इति अपि स्वीकुर्मः खलु न न न न न सुबन्तम् उपपदं भावार्थे अस्ति इति न सुबन्तम् उपपदं भावार्थे इति नास्ति सुबन्तम् उपपदं भावार्थे अस्ति इति नास्ति ब्रह्म इति पदं भावार्थे अस्ति इति न अत्र ब्रह्मभूयम् इति यत् पदं लब्धं तत् पदं भावार्थे तत् पदं तस्य अर्थः कः ब्रह्मत्वम् इति अर्थः ब्रह्मभूयं नाम ब्रह्मत्वम् अस्तु ब्रह्मभूयम् इत्यस्य ब्रह्मणः भावः इदानीं ब्रह्मत्वं गतः इत्युक्ते दिवङ्गतः इति एव अर्थः वा न न न न न दिवङ्गतः इति अर्थः नास्ति अस्तु क्षम्यतां न न न दिवङ्गतः इति अर्थः नास्ति ब्रह्मणः भावः ज्ञानं प्राप्तः इत्यस्मिन् इत्युक्ते यः ब्रह्मचर्यभावस्य पालनं करोति सर्वदा सर्वं ब्रह्म एव इति पश्यति सः यदा खादति तदानीं तत्र अन्नमपि ब्रह्म अस्ति यः खादति सः अपि ब्रह्म
तदनन्तरं तत्र पठनं तदपि ब्रह्म सर्वं ब्रह्म इति यस्य भावः अस्ति खलु तादृशब्रह्मत्वं गतः इति अर्थः। अस्तु भगिनि, क्षम्यतां भगिनि। देवत्वं गतः इति अपि अस्ति खलु, अतः किञ्चित् भ्रमः जातः। देवत्वं गतः इत्युक्ते दिव्यभावं प्राप्तम् इति अर्थः। दिव्यभावः येन प्राप्तः तदानीं देवत्वं प्राप्तः। देवत्वम् इत्युक्ते स्टेट् आफ् देवः इत्युक्ते दिव्यभावः। हा हा भगिनि। अस्तु खलु, अत्र कोऽपि संशयः अस्ति वा? अत्र भुवः न भगिनि, अवगतवती। भुवः भावे इति अस्ति। भुवः इत्यस्य पञ्चमी विभक्तिः अस्ति। भुवः पञ्चमी विभक्तिः अस्ति इति कृत्वा भुवः इति षष्ठी विभक्तिः नास्ति, भुवः इति पञ्चमी विभक्तिः। पञ्चमी विभक्तिः अस्ति इति कृत्वा तस्मात् क्यप्रत्ययस्य विधानम्। अत्र क्यप्रत्ययस्य अनुवृत्तिः अपि भवति, तस्मात् क्यप्रत्ययस्य विधानम्। इदानीं कस्मात् क्यप्रत्ययः विधीयते इति चेत् भुवः, भूधातोः भुवः, भूधातोः पञ्चमी विभक्तिः भुवः। भूधातोः यदा अनुकरणं कुर्मः कृत् प्रत्ययं योजयित्वा भूधातोः प्रातिपदिकं यदा लभ्यते, भू इति प्रातिपदिकं, तस्मात् पञ्चमी विभक्तिप्रत्ययं प्रत्ययः पञ्चमी विभक्त्यन्तं प्रत्ययं योजयामः चेत् भुवः इति शब्दः लभ्यते। तर्हि भुवः इत्युक्ते भूधातुभ्यः क्यप् प्रत्ययस्य विधानम् इत्यर्थः। सुबन्ते उपपदे अनुपसर्गे सुबन्ते उपपदे भूधातुतः क्यप् प्रत्ययस्य विधानं यः शब्दः लभ्यते सः शब्दः भावार्थे भवति। भावः इत्युक्ते जस्ट् इण्डिकेटिङ्ग् अ स्टेट्। भगिनी अत्र क्यप् कित् प्रत्ययः वा? क्यप् इति कित् प्रत्ययः। क्यप् प्रत्ययः वस्तुतः आर्धधातुकप्रत्ययः अस्ति खलु। हा, क्यप् प्रत्ययः किञ्चित् भिन्नः आर्धधातुकं शेषः इत्यनेन आर्धधातुकप्रत्ययः। पित् अपि अस्ति, परन्तु आर्धधातुकप्रक्रियायां पित्वस्य महत्त्वं नास्ति खलु, यतोहि सार्वधातुकम् अपित् इत्यनेन पित्वम् अपित्वम् इति यस्य महत्त्वं सार्वधातुकप्रक्रियायामेव भवति। यतोहि सार्वधातुकम् अपित् निद्वद् भवति इत्यत्र उक्तमस्ति। तर्हि पित्वं नास्ति चेत् अपित् अस्ति चेत् निद्वद्भावः इति वदति। तर्हि प्रक्रियायां कुत्रापि पित्वस्य महत्त्वं नास्ति। अतः अत्र पित् इति प्रायः किमर्थं क्यप् इत्यत्र पित् इति चेत् प्रायः किमपि स्वरविधानं किमपि स्यात्, परन्तु अत्र ह्रस्वस्य पिति कृति तुक् इति एकं सूत्रमस्ति खलु, ह्रस्वस्य पिति तुक्। तर्हि ह्रस्वस्वरः अस्ति चेत् तस्मात् तुक् आगमः भवितुमर्हति, क्यपि अपिति कृति पिति। अन्यत्र प्रयोगः पकारस्य अत्र अस्मिन् सूत्रे तु नास्ति, परन्तु अन्यत्र भवितुमर्हति। यत्र ह्रस्वस्वरः अस्ति, इदानीं भू इति धातुः तु दीर्घः अस्ति खलु, तत्र ह्रस्वः नास्ति, अतः ब्रह्मभूत्य इति नास्ति तत्र, परन्तु ह्रस्वस्वरः अस्ति चेत् अन्यत्र भवितुमर्हति। अस्तु अस्तु, अग्रे गच्छामः वा? तत्र क्षम्यताम्, उदाहरणद्वयमेव स्वीकर्तव्यं वा तत्र, नो चेत् अन्ये अपि कर्तुं शक्नुमः? इतोपि उदाहरणानि कुत्रचित् काव्येषु अस्ति वा इति न जाने, मया अन्वेषणं न कृतं। भवन्तः अस्य विषये अन्यानि उदाहरणानि भवद्भिः प्राप्यन्ते चेत् योजयितुं शक्नुमः, परन्तु मया न होम्वर्क् न कृतं मया। यत्
सूत्रार्थे दत्तं तत्र न मम प्रश्नः अस्ति एते उदाहरणद्वयमेव भवन्ति वा नो भवतः वा नो अन्ये अपि भवन्ति वा इति अस्ति यत् समासे वयं पश्यामः केचन समासाः उदाहरणानि एकः एव समासः भवति अन्ये उदाहरणानि न भवन्ति तथा एव एवमपि अस्ति वा इति मम प्रश्नः इति मम अत्र अहं किं वदामि इति चेत् एतानि उदाहरणानि शिष्टप्रयोगरूपेण वयं स्वीकर्तुं शक्नुमः अन्यानि अपि उदाहरणानि सन्ति वा इति चेत् साहित्यं पठनीयं तावदेव साहित्येषु कुत्रचित् प्रयोगः अस्ति चेत् तादृश उदाहरणं भवितुमर्हति अत्र समासस्य प्रसङ्गे सर्वत्र एवमेव अन्यानि उदाहरणानि सन्ति वा इति चेत् न जाने प्रयोगः भवितुमर्हति अहं न जानामि तावदेव अत्र यानि दत्तानि तानि तु अहं जानामि समीचीनम् अस्तु तर्हि तृतीयम् उदाहरणं हनस्ते च माम् उक्तवती वा भगिनी? आं भगिनि अस्ति हनस्त च तृतीयाध्यायस्य प्रथमपादस्य 8अधिकशततमं सूत्रं सुबन्ते उपपदे अनुपसर्गे भावे हन् धातोः अत्र सुबन्ते उपपदे अनुपसर्गे सर्वम् अनुवृत्तिरूपेण आगच्छति भावे इत्यपि हनस्त इत्यत्र हन् इति धातु अस्तु क्यप् भवति क्यप् इति च इति अस्ति इति कृत्वा अस्तु क्यप् भवति तकारश्चान्तादेशः तकारः च अन्तादेशः अर्थात् हन् धातोः नकारस्य स्थाने तकारादेशः भवति ब्रह्म हत्या द किलिंग ऑफ अ ब्राह्मण ब्रह्मणो हननम् ब्रह्मणो हननम् अश्वहत्या द किलिंग ऑफ अ हॉर्स अश्वस्य हननम् स्त्रीत्व विवक्षायां टाप् प्रत्ययः भवति अग्रिमं सूत्रं हनस्त च अत्र पूर्वस्मात् सूत्रात् सुबन्ते उपपदे अनुपसर्गे भावे इति अनुवृत्ति अनुवर्तन्ते अपि च सूत्रे च इति किमर्थं चेत् क्यप् भवति इति तदपि पूर्वस्मात् सूत्रात् तत्र वदः सुपि क्यप् च तत्र किमर्थं च भगिनी वदः सुपि क्यप् च अत्र च इति केवलं क्यप् इति कथं वा अवगच्छामः यत् अपि भवितुमर्हति वा न न न पश्यतु केवलं क्यप् न वदः सुपि क्यप्च इत्यस्मात् पूर्वं किमस्ति सूत्रम् दृष्ट्वा वदामि इत्युक्ते तत्र पूर्वं कुत्रचित् विधानमस्ति अस्तु अत्र सूत्रे तु क्यप् मह्यं करणम् इति तस् इत्युक्ते पूर्वं वदः सुपि क्यप्च इत्यस्मात् पूर्वं कुत्रचित् यत् प्रत्ययः अस्ति यत् चकारग्रहणेन यत् प्रत्ययः इति अवगम्यते तत्र तदनन्तरं भुवः भावे इत्यत्र यत् प्रत्ययस्य विधानं नास्ति यतोहि मध्ये इदानीं क्यप् प्रत्ययस्य विधानं जातं खलु अतः अस्तु अस्तु भुवः भावे इत्यत्र क्यप् प्रत्ययस्य विधानं तर्हि पुनः अत्र चकारग्रहणेन क्यप् इत्यस्य अनुवर्तनं न तु यत् अचो यत् इति सूत्रमस्ति पूर्वं
ततः यत् इति अनुवृत्ति रूपेण आयाति अपि च क्यप् इति सूत्रे एव अस्ति इति कृत्वा क्यप् यत् द्वयोः तत्र प्रयोगः दृश्यते परन्तु अग्रिमं सूत्रं तु हनस्त च इत्यत्र केवलं क्यप् इत्यस्य एव अनुवृत्ति एतत् सर्वं व्याख्यानं दृष्ट्वा एव अवगच्छामः खलु भगिनि आमामां व्याकरणं दृष्ट्वा अवगच्छामः इत्युक्ते एतादृशशैली अन्यत्रापि दृश्यते खलु किं कुत्र अनुवर्तते इति अन्यत्रापि दृश्यते अत्र हनः त च अनः त च त इति लुप्तविभक्तिकं पदं त इति तत्र वस्तुतः प्रथमविभक्तौ अस्ति त इति तः इति भवेत् तः इति भवेत् परन्तु त इति अत्र दत्तमस्ति विभक्तेः लोपः कृतः अस्ति त इत्यनेन हनः इति हनः त हनः इत्यनेन अत्र पञ्चमी विभक्तिः नास्ति हनः इति षष्ठीविभक्तिः हनः तत्र नकारस्य स्थाने त आयाति इति वा हा नकारस्य स्थाने त आयति अतः हत् इति भवति क्यप् प्रत्ययं योजयामः चेत् हत्य स्त्रीलिङ्गे ताप्रत्ययं हत्या ब्रह्महत्या हत्या इति हत्या सर्वदा स्त्रीप्रत्यय एव वा ब्रह्महत्या इति एव भवति खलु हत्या एकवारं वदामि हनस्त च इति सूत्रं सुबन्ते उपपदे अनुपसर्गे भावे इति अनुवृत्तिरूपेण आगच्छन्ति हन् धातोः हनः इत्युक्ते हन् धातोः त भवति कदा भवति क्यप् न यदा हन् धातोः किं पूर्वं सुबन्तं भवति अनुपसर्गसुबन्तं भवति उपपदम् अनुपसर्गं सुबन्तं भवति तदा हन् धातोः नकारस्य स्थाने तकारादेशः भवति क्यप् प्रत्ययस्य कृदन्तक्यप् प्रत्ययः यदा योजयामः तदा उदाहरणरूपेण ब्रह्म योगः हन् योगः क्यप् तदा क्यप् इति आर्धधातुकप्रत्ययः अतः किं भवति किमपि न भवति केवलं हन् इत्यस्य नकारस्य स्थाने तकारः आयाति क्यप् इत्यस्य इत्वर्णानां लोपः भवति अपि च य इति अवशिष्यते सो ब्रह्महत्य इति भवति अनन्तरं टाप् प्रत्ययस्य योजनेन ब्रह्महत्या इदानीं सुप्रत्ययः योजयित्वा ब्रह्महत्या इति सुबन्तपदं समस्तपदम् उपपदसमस्तपदं समासः आम् उपपदसमासः सम्यक् वा भगिनी अश्वस्य हननं तदपि अश्वहत्या इति अश्वहत्या ब्रह्महत्या अत्र तु अन्ये अपि हत्या इति योजयामः खलु प्रयोगः जनहत्या एवं प्रयोगः अस्ति केवलं हत्या अपि अस्ति खलु केवलं हत्या इति भिन्नवार्ता हत्या इति पदं भवेत् परन्तु तत्र भिन्नप्रत्ययः भवेत् समस्तपदस्य यः क्रप्रत्ययः यः विधीयते सः प्रत्ययः तु सुबन्ते उपपदे एव भवति ब्रह्म इति शब्दः नास्ति चेत् उपपदरूपेण तदानीं क्यप्रत्ययस्य विधानमपि न भवति अनेन सूत्रेण षष्ठीतत्पुरुषः अपि भवितुम् अर्हति वा भगिनी ब्रह्मणः हत्या हत्या इति सुबन्तपदं
भिन्नरूपेण प्राप्नुमः। ब्रह्मणः हत्या इति ब्रह्महत्या इत्यपि भवति खलु, तत्र उपपदसमासः नास्ति। नो, ब्रह्मणः हत्या इति षष्ठी तत्पुरुषसमासः इति वदति वा? तदपि भवितुमर्हति खलु। अश्वस्य हत्या, ब्रह्मणः हत्या इति वदति चेत् न, ब्रह्मणः हत्या इति ब्रह्मणः वा ब्राह्मणः वा? ब्रह्मणः खलु। ब्रह्म ब्रह्मणि ब्रह्म ब्रह्म न, अत्र ब्रह्मन् इति शब्दः खलु, अथवा ब्राह्मणः हननं तत् समीचीनं नास्ति खलु। न न, ब्रह्महत्या इति हननम् अथवा ब्राह्मणः हत्या इति वदति चेत् तत्र कीदृशसम्बन्धः इष्टः इत्युक्ते ब्राह्मणं हन्ति इत्यस्मिन् अर्थे ब्राह्मणः हत्या, तत्र हननक्रियायाः कर्म अस्ति ब्राह्मणः। तत्र तु षष्ठीतत्पुरुषसमासः कर्तृकर्मणो कृति इति, तत् कर्तृकर्मणो कृति इत्यनेन तत्र षष्ठी आयाति खलु। कर्मणः षष्ठी, ब्रह्मणः हत्या इति षष्ठीपुरुषसमासः तत्र। किं श्रूयते वा? एकक्षणं भगिनि, किमस्ति विजयलक्ष्मी भगिनी, श्रूयते वा? हत्या इति केवलं हत्या इत्यस्य अर्थः अत्र अस्ति हन् योगः भावे क्यप्, हननं वधः, यथा ब्रह्महत्या समानमेव। इत्यत्र केवलं शब्दः, हिंसागत्योः यत् इति अस्ति कुत्र शब्दार्थकौस्तुभं तत्र हन् हिंसागत्योः यत् प्रत्ययः, यत् प्रत्ययः अस्ति, तत्र क्यप् प्रत्ययः नास्ति। अतः क्यप् यत् द्वयोः योजयितुं शक्नुमः इति वा? न न न न न न न न, तत्र केवलं हत्या इति शब्दः अस्ति भगिनी। तत्र यत् प्रत्ययस्य विधानार्थं हत्या इति शब्दः निष्पद्यते। अत्र तु क्यप् प्रत्ययस्य योजनं केवलं ब्रह्म इति उपपदम् अस्ति चेदेव भवति, अन्यथा नास्ति। अतः अत्र ब्रह्महत्या इति यः शब्दः निष्पन्नः, सः शब्दः भावार्थे अस्ति। ब्रह्महत्या इति शब्दः भावार्थे अस्ति, तस्य अर्थः अस्ति ब्राह्मणः हननम् इति अस्ति। भगिनी, तत्र मम प्रश्नः अस्ति, पृच्छामि वा? विजयलक्ष्मी भगिनी समापितं वा? न, वदतु वदतु। तत्र भावार्थे कथं भवति? यदि साक्षात् ब्रह्मणः तत्र ब्राह्मण हत्या इति वदति तर्हि तत्र भावार्थे कथं भवति भगिनि? भावे इति उक्तं किल, तत्र साक्षात् अर्थः न भवेत् किल? तदर्थं तत्र अर्थः दत्तः खलु। ब्राह्मणः हननं, हनने प्राधान्यम् अस्ति, क्रियायां प्राधान्यं। तत्र हत्या इत्यनेन हननम् इति अर्थः। हननं तत्तु अवगतं भगिनि, परन्तु अश्वहत्या इति वदामः तत्र तु साक्षात् भावार्थे नास्ति किल। तत्र तु यदि अश्वहत्या इति वदामः तर्हि अश्वहत्या इत्यनेन किम् अवगम्यते भवत्या? तत् किलिङ्ग् आफ् द हार्स् इति लिखितवती किल। किल्लिङ्ग् इत्युक्ते क्रिया एव खलु, भावः खलु किल्लिङ्ग्। ओ एवं वा? अस्तु अस्तु। उपरि यत् सूत्रम् अस्ति ब्रह्मभूयं गतः, तस्मिन् तु ब्रह्मभावः इति स्वीकृतः अस्ति किल। तत्र अतः एव क्लेशः। भावः इत्यस्य क्रिया इत्यपि अर्थः भवितुम् अर्हति, यथा अत्र भावः इत्यनेन ब्रह्मत्वम् इत्यपि अर्थः भवितुम्।
कण्डीशन् इत्यपि अर्थः भवितुम् एवं वा अस्तु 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 द्वितीयः प्रश्नः अपि अस्ति भगिनी तत्र हन् इति हनः त च सूत्रमस्ति हनः त च किल तत्र सूत्रं किं भवति हनः त च हनः त च तत्र हनः इति षष्ट्यन्तम् इति भवत्या उक्तं नकारस्य स्थाने तकारः भवति परन्तु हन् धातोः अनन्तरं तत्र क्यप् प्रत्ययः अत्रापि पञ्चमी इत्येव भवेत् हनः इति पञ्चमी भवेत् हनः षष्ठी नास्ति अष्टाध्यायमध्ये षष्ठी इति दत्तमस्ति तत्तु प्रायः दोषाय अस्ति यतोहि हनः इति धातुतः क्यप् प्रत्ययस्य विधानमस्ति खलु यथा पूर्वं भुवः इति पञ्चमी आसीत् तथैव हनः इति पञ्चमी परन्तु तकारः कथं भवति न तत्र तकारः कथं भवति यदि षष्ट्यन्तं नास्ति नकारस्य स्थाने तकारः कथं भवति भगिनि तर्हि पञ्चम्यन्तम् इति वदामः तर्हि तत्र नकारस्य स्थाने तकारः न भवति किल साक्षात् परे इत्युक्ते अत्र प्रायः तत्र हनः इत्यस्य द्विवारम् आवृत्तिः भवेत् हनः इति एकवारं भवेत् हनः धातुतः क्यप् प्रत्ययस्य विधानम् इति एकवारं हनः इति षष्ट्यन्तम् अस्ति तर्हि हनः नकारस्य तकारादेशः इति हनः इति षष्ट्यन्तम् ओ एवं वा अस्तु अस्तु तर्हि तु सम्यक् अतः ततः मम प्रश्नः जातः कथं तत्र पञ्चम्यन्तम् इति एव अवगन्तव्यम् अस्माभिः यतोहि इत्युक्ते नो चेत् क्लेशः अस्ति अतः हन् इति पञ्चम्यन्तम् अस्ति चेत् तस्मात् तत्र प्रत्ययस्य विधानं हनः इति षष्ट्यन्तं स्थाने अस्ति तस्य तत्र तकार अन्तादेशः अलोन्त्यस्य इति तत्तु सम्यक् तर्हि सम्यक् अस्ति अत्र परन्तु हनः धातोः इति षष्ठी एव भवति खलु भगिनि हनः धातोः नकारस्य स्थाने तकारादेशः तत्र षष्ठी तथैव मया उक्तं हनः इत्यत्र द्विवारम् आवृत्तिः एकवारं पञ्चमी विभक्तिरूपेण तदानीं तस्मात् क्यप् प्रत्ययस्य विधानम् अनन्तरं षष्ट्यन्तरूपेण हन् धातोः नकारस्य तकारादेशः इति तत्र षष्ठी अस्तु यतो इदं सूत्रमपि किञ्चित् विचित्रम् अस्ति अत्र प्रत्ययविधानमपि अस्ति तकारादेशः अपि अस्ति त च इति उक्तम् अत्र हनः त च इदानीं च इत्यनेन च इत्यनेन किम् अस्ति क्यप् च क्यप् च इति अस्ति वा तकारः च अन्तादेशः तकारः च अन्तादेशः इति अस्ति वा इत्युक्ते हनः पूर्वस्मात् सूत्रात् क्यप् इति अस्ति अनुवृत्तिः हनः क्यप् तकारः च अन्तादेशः इति अस्ति वा तदपि भवितुमर्हति तथैव अस्ति यतोहि भूमि भावो तत्र तु च नास्ति तत्र एवमेव क्यप् आगच्छति अत्र हनः अत्रापि क्यप् एवमेव भवति अत्र च इत्यनेन तकारः च अन्तादेशः त च आं भगिनि अस्तु अग्रे गच्छामः वा अस्तु इत्युक्ते तस्य सर्वस्य एकवारम् आस्वादः भवतु इति एव इत्युक्ते एतत् सर्वं स्मर्तुमपि न शक्नुमः कदाचित् स्मर्तुं शक्यते परन्तु द्विवारं वयं पठामः तदानीं मनसि आयाति परन्तु नो चेत् तत्र केवलम् आस्वादः एव बहूनि सूत्राणि सन्ति अस्तु तर्हि इदानीं किञ्चित् अग्रे गच्छामः किं शुभदा भगिनी पठितुमिच्छति वा आं भगिनि पठामि अग्रिमं सूत्रं राजसूय सूर्यमृषोद्य रुच्यकुप्य कृष्ट पच्याव्यत्याः
राजसूय सूर्यमृषोद्य रुच्य कुप्य कृष्टपच्यावस्यत्याः इति सूत्रम्। तृतीय अध्याये प्रथमे पादे शतोत्तरचतुर्दशं सूत्रम्। राजसूय सूर्य मृषोद्य रुच्य कुप्य कृष्टपच्य अव्यच्य इत्येते शब्दाः क्यपि निपात्यन्ते। राज्ञा सूयते इति राजसूयः, that yajna which is performed by a king, mrusha udyate asmin iti mrushodyam, that speech or context in which untruth or falsehood, rochate iti ruchyam, that which pleases, is agreeable or shines, kopyam na bhavati iti kupyam, that which is not an object of anger. कोप्यं न भवति इति कुप्यम्। कृष्टे पच्यन्ते इति कृष्टपच्याः, स्वयं पच्यमाना ओषधयः, herbs, crops that ripen by themselves in plowed land, न व्यथते इति अव्यथ्यः, that which does not waver, suffer or feel pain. तर्हि अत्र राजसूय केचन शब्दाः अत्र दत्ताः सन्ति। राजसूय सूर्य मृषोद्य रुच्य कुप्य कृष्टपच्य अव्यच्य इति शब्दाः भवन्ति। तस्मात् अनन्तरं इति शब्दाः क्यपि निपात्यन्ते। तर्हि क्यपि निपात्यन्ते। तर्हि अत्र राज्ञा सूयते इति राजसूयः इति एकम् उदाहरणं नयामः चेत्, तर्हि that यज्ञ which is performed by a king, राज्ञा सूयते इति तृतीया तत्पुरुषः समासः इति दृश्यते। राजसूयः, तर्हि राजसूयः, तर्हि क्यप् प्रत्यये कुत्र भवति भगिनि? राज्ञा नाम तत्पुरुषः इति उक्तवती वा? राज्ञा इति दृश्यते, अतः मया चिन्तितं। न, सूयते इति तिङन्तमस्ति खलु, कथं तृतीया तत्पुरुषः? क्षम्यताम्, आमां क्षम्यतां। राज्ञा सूयते, अत्र कर्मणि प्रयोगः अस्ति। राज्ञा सूयते इति राजसूयः, तर्हि राजन् इति उपपदे, राजन् इति उपपदे सु इति धातुतः क्यप् प्रत्ययः भवति चेत् राजसूय इति शब्दस्य निपातनं भवति इति। तत्र प्रकृतिप्रत्ययस्य कोऽपि अन्वयः न दृश्यते, अतः निपात्यन्ते इति उक्तमस्ति। तर्हि राजन् सु इति धातुः क्यप् इति, क्यपि परे राजसूय इति निपातनं भवति। राजसूयः इति। मृषा उद्यते अस्मिन्, उद्यते इति कः धातुः भवेत्? उद्यते, वदति इति वा? वद धातुतः, हा, वद धातुतः। मृषा इत्युक्ते फाल्स्, असत्यम्, असत्यम् इत्यर्थः। मृषोद्यम्, मृषा सम्प्रसारणं, यक् प्रत्ययः अस्ति, अतः कित्वात् सम्प्रसारणं भूत्वा उद्यते। कर्मणि प्रयोगः, कर्मणि प्रयोगः। तर्हि उद्यते इति यक्, आर्धधातुके यक् इति यक् प्रत्ययः कर्मणि प्रयोगः। तर्हि कित्वात् वद् इत्यस्य वकारस्य सम्प्रसारणं भूत्वा उद्यते इति भवति। मृषा उद्यते अस्मिन् इति। अत्र अपि मृष् इति धातुः, मृष् इति उपपदम्, उपपदे मृष् इति उपपदे सति वद धातुतः क्यप् प्रत्ययः भवति। यदा भवति तदा मृषोद्यम् इति निपात्यते।
मृषोद्य इति निपात्यते, मृषोद्यम् इति तत्र विभक्तियोजनेन भवति। रोचते, रुच्य इति अन्यत्। सूर्य अपि अस्ति, सूर्यस्य किमपि न दत्तम् अत्र। सूर्य मृषोद्य प्रथमसूत्रात् एव भवति खलु, ब्रह्मोद्यं मृषोद्यम्। ब्रह्मोद्यम् वदधातुतः इति कृत्वा वा? अस्तु, उपसर्ग इति वर्तते, वदधातुतः सुबन्ते उपपदे अनुपसर्गे, परन्तु अत्र तु निपातनम् इति उक्तमस्ति, तत्र प्रकृतिप्रत्ययस्य योजनेन भवति इति मन्ये। अत्र केवलं निपातनमेव अस्ति, यथा दत्तं तथा एव स्वीकरणीयमिति खलु भगिनि? अत्र प्रत्ययः प्रकृति इति न चिन्तनीयम्। अत्र राजसूय इति शब्दः निपात्यते, क्यप् प्रत्ययं योजयित्वा शब्दः एव निपात्यते। तर्हि तत्र वद इत्यतः ब्रह्मोद्यं यथा अस्माभिः दृष्टं, तत्र तु प्रकृतिप्रत्ययस्य एका प्रक्रिया भवति, अत्र तु तादृशी प्रक्रिया न चिन्तनीया इति मन्ये। तर्हि मृषा उद्यते अस्मिन् अत्रापि केवलं निपातनरूपेण एव तत्र स्वीकर्तव्यमिति। तत्र अन्यथा वदः सुपि क्यप् च इत्यनेन भवितुम् अर्हति स्म, परन्तु अत्र तत् न चिन्तनीयं। तत्र यत् प्रत्ययस्य विधानं न अपेक्षितम्। प्रथमसूत्रे यदा भवति वदः सुपि क्यप् च इत्यत्र तत्र यत् प्रत्ययस्य अपि विधानं भविष्यति खलु। अत्र मृषोद्यं मृषवद्यम् इति रूपद्वयम् अत्र एकमेव रूपं, केवलं क्यप् अस्ति, तद् निपात्यते। अस्तु भगिनि, तर्हि मृषोद्यम् इति अस्ति। that speech context in which the untruth or falsehood iti. तर्हि रोचते इति रुच्यम्, अत्रापि रुच् धातुतः क्यप् प्रत्ययः। अत्र कस्यापि किं वदनीयम्, उपपदस्य अत्र व्यवधानं नास्ति। रुच् इत्यतः रोचते इत्यतः एव that which pleases is agreeable or shines, तर्हि रुच् योगः क्यप् इति एव भवेत्। तत्र रुच्यम् इति निपातनं भवति। कोप्यं न भवति इति कुप्यम्, अत्र न अवगतं भगिनि। कोप्यं न भवति तत्र दोषः अस्ति खलु, कोप्यं न भवति, अष्टाध्याय्यां भिन्नं किमपि लिखितमस्ति। कुप्यम् इति तु यत् कोपं भवति चेत् अथवा कोप्यं भवति चेत् कुप्यम् इति। गुपेर् आदेः कत्वं च संज्ञायां कुप्यम् इति अस्ति। एकक्षणं भगिनि, अत्र एकं वदामि। भवत्याः प्रश्नः आसीत् खलु, तस्य उत्तरम् इदानीं वदामि। सरति सुवति वा सूर्यः इत्यपि तत्र भवेत्। तत्र सूर्यः इति शब्दः अपि अस्ति खलु, तत्र सरति सुवति वा सूर्यः इति तदपि योजनीयं, तत्र त्यक्तमासीत्। इदानीं किम् उक्तवती, कुप्यम् इति वा? किं भगिनी, सूर्य इत्यस्य पुनः एकवारं कृपया वदतु। सरति सुवति, सरति सुवति वा सूर्यः? सरति, अच्छा, सरति सुवति। sun which literally moves in the sky, or that which impels creation to action इति वासु। तर्हि अत्र धातुः कः स्वीकर्तव्यः सूर्य इत्यस्मिन्? न, इदानीम् अत्र धातोः चिन्तनमेव नास्ति, साक्षात् पदं दीयते, साक्षात् पदं दीयते। सूर्यः इत्यत्र सुधातुतः क्यप् प्रत्ययं योजयित्वा तत्र रेपस्य निपातनं सर्वं क्रियते। अतः एव इत्युक्ते एकस्य शब्दस्य निष्पादनार्थं तत्र इतोपि सूत्राणि अपेक्षितानि, अतः एव साक्षात् शब्दः एव दीयते। अस्तु, इदानीं कुप्यम् इत्यस्य किम् अस्ति?
सिद्धान्तकौमुद्यां न गुपेर् आदेः कत्वं च संज्ञायां सुवर्णरजतभिन्नं धनं कुप्यं गोप्यम् अन्यत् इति अस्ति। न कुप्यम् इति शब्दस्य सुवर्णरजतभिन्नं धनं न तस्य बहवः अर्थाः भवितुमर्हति खलु। कुप्यम् इति शब्दस्य एकः एव अर्थः इति नास्ति खलु। द्रष्टव्यं भगिनि। अत्र कुप्यम् इति शब्दस्य विषये चिन्तनं अनन्तरं पश्यामः। तत्र कुप्यम् इति शब्दस्य यद् विजयलक्ष्मी भगिनी वदति तत्र कौमुद्यां दत्तमस्ति। गुप्तातोः कत्वं कृत्वा क्यप्रत्ययं योजयित्वा कुप्यं सुवर्णरजतभिन्नं धनं कुप्यम् इति तत्र दत्तम्। गोप्यम् अन्यत् इति अस्ति। गोप्यम् अन्यत् गुप् योगः क्यप् तस्य कुत्वं भवति कुप्यम् इति भवति इति। अन्यत् रूपं गोप्यं कुप्यम् अथवा गोप्यं। कुप्यम् इत्यस्य अर्थः एव बेस् मेटल् इत्येव अस्ति भगिनि। कोपस्य तत्र किमपि नास्ति वा? ओके। ताम्रादिधातोः उप्यकं रूप्यकं तादृश साहित्ये अस्ति। कुप्यम् इति ताम्रादि धनम् इत्यस्मिन् अर्थे रघुवंशे कुत्रापि आगतम्। ओके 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 तस्मिन् अर्थे एव वयं स्वीकुर्मः। बेस् मेटल् अदर् देन् गोल्ड् एण्ड् सिल्वर् स्वीकुर्मः। कुप्यम् कोप्यम् इत्युक्ते कोप्यं न भवति इत्युक्ते कथं भवति? कोपः न भवति इत्येव खलु। कोप्यं कथं? कोप्यं न भवति इत्युक्ते कोपः न भवति इति तत्र दत्तमस्ति। तत् पश्यामि अत्र किमर्थम् एवं दत्तम् इति। अस्तु अस्तु इदानीं द्रष्टव्यम्। अस्तु तर्हि कोप्यम् इति शब्दस्य एकः एव अर्थः अस्ति वा? कोशे दृष्टवती वा? कोप्यम् इत्यनेन कुप्यं संज्ञायाम् इति एव अर्थः अस्ति इति मन्ये। कुप्यं संज्ञायाम् इति वक्तव्यम् इति भाष्यकारः वदति। कुप्यं संज्ञायाम्, अतः मेटल् इति एव अर्थः अस्ति, तस्य अन्य कोऽपि अर्थः नास्ति। अतः कोप्यं न भवति इति अत्र प्रायः न तथा न स्यात्। राज्ञा श्रूयते इति राजसूयः। तर्हि अत्र विग्रहवाक्यं किम् अस्ति? कोप्यं स्वर्णरजत भिन्नं धनं कुप्यम् इत्येव वक्तव्यं, तावदेव वक्तव्यम्। तर्हि कोप्यं न भवति इति कुप्यम् इति न। स्वर्णरजतभिन्नं धनं कुप्यम् इति वक्तव्यम्। अस्तु अस्तु तर्हि अग्रे कृष्टे पच्यन्ते, कृष्टे पच्यन्ते इति कृष्टपच्याः। कृष्टे नाम कृष्ट, कृष्टे पच्यन्ते। कृष्ट इत्युक्ते लेण्ड्। ओ अस्तु। कृष्टक्षेत्रम् इति। अस्तु। कृष्यते यत् तत् कृष्ट। कृषियोगः कर्मणि क्त इति। कृष्टे, कृष्टे पच्यन्ते इति कृष्टपच्याः, स्वयं पच्यमाना औषधयः। अत्र दत्तमस्ति हर्ब्स्, किमस्ति, हर्ब्स् क्राप्स् that ripen by themselves in plowed land. तर्हि केनापि वपनं कृतम् इति सर्वं नास्ति। स्वयमेव ते तानि सस्यानि तत्र भवन्ति
स्वयमेव भवन्ति कृष्टे क्षेत्रे इति औषधानि वा तादृशानि सस्यानि इति स्वयमेव भवन्ति रैपन् स्वयं पच्यमाना ओषधयः तर्हि अत्र कृष्टे पच्यन्ते कृष्टपच्या अत्रापि कृष्टपच् क्यप् इति अस्ति चेत् कृष्टपच्या इति भवति निपातनात् भवति तत्र प्रक्रिया नास्ति इति न व्यथते इति अव्यथ्यः न व्यथते that which does not waver suffer or feel pain अत्रापि न व्यथते अव्यथ्यः व्यथ धातुतः क्यप् प्रत्ययः न व्यथते तस्य तत्र नय अस्ति अतः अव्यथ्यः इति भवति अत्र किं लिखितमस्ति राज्ञा सूयते इति राजसूयः मृषा उद्यते अस्मिन् इति मृषोद्यं रोचते इति रुच्यम् अत्र कोप्यं न भवति इति भवति परिष्कारं करिष्यति खलु कृष्टे पच्यन्ते इति कृष्टपच्याः स्वयं पच्यमाना ओषधयः न व्यथते इति अव्यथ्यः रुच्यः कुप्यः कृष्टपच्यः अव्यथ्यः इति उदाहरणानि भवन्ति तत्र उदाहरणानि समानानि भगिनि अत्र यद् लिखितं तदेव केवलं झटिति द्रष्टव्यं चेत् अत्र द्रष्टुं शक्यते अस्तु अस्तु धन्यवादः तत्र केवलं कोप्यं न भवति इति कुप्यम् इति तत् समीचीनं नास्ति इति वदति कुतः तत् प्राप्तमया इति द्रष्टव्यम् ओके अत्र कोऽपि संशयः अस्ति वा भगिनी सूत्रार्थः एकवारं सारांशरूपेण वदति किम् सूत्रार्थः किमपि नास्ति केवलं शब्दानां निपातनम् अस्ति क्यप् प्रत्ययं योजयित्वा शब्दानां निपातनं राज्ञा सूयते इति राजसूयः इति शब्दस्य निपातनं क्रियते अनेन सूत्रेण सरति सुवति वा सूर्यः इति सूर्यः इति शब्दस्य निपातनं क्रियते किमर्थम् एवं क्रियते इति चेत् सूर्यः इति शब्दस्य निष्पादनार्थं सु इति धातुः अस्ति क्यप् इति प्रत्ययः अस्ति मध्ये रेपः अपि आयाति तत्र तदर्थं तत्र भिन्नं सूत्रं किमपि करणीयम् अतः तत्सर्वं मास्तु इति कृत्वा अत्र साक्षात् शब्दः एव निपात्यते इति उपपदसंज्ञा निपात्यते इति अर्थः वा न साक्षात् समस्तपदं निपात्यते साक्षात् किं पदम् आवश्यकम् इत्युक्ते सर्वत्र उपपदसमासः अस्ति इति नास्ति अत्र पश्यतु राजसूयः इत्यत्र उपपदसमासः अस्ति राज्ञा सूयते इति राजसूयः तत्र उपपदसमासः अस्ति अन्यत्र सर्वत्र उपपदसमासः कुत्र अस्ति मृषा उद्यते इत्यत्र उपपदसमासः भवितुमर्हति परन्तु सूर्यः रुच्यं कुप्यं तत्र तु समासः उपपदसमासः नास्ति पृष्ठे पच्यः तत्र तु अस्ति उपपदसमासः अस्ति तत्र पृष्ठे पच्यः न व्यथते अव्यथ्यः तत्र तु उपपदसमासः इति न दृश्यते खलु अतः सर्वत्र उपपदसमासः अस्ति इति नास्ति केवलं साक्षात् एतेषां शब्दानां निपातनं न व्यथ्यते इति अव्यथ्यः अत्रापि न व्यथ्यते इति तत्र किम् अस्ति क्रियापदमेव दत्तमस्ति न व्यथ्यते अव्यथ्यः न व्यथते योगः क्यप् अव्यथ्यः न व्यथते न व्यत् इति धातुः किमपि अस्ति तस्मात् क्यप् व्यथ्यः न व्यथ्य न व्यत् योगः क्यप् अव्यथ्य इति अस्ति तर्हि तत्र उपपदसमासरूपेण एव अस्ति अत्रापि
न इति सुबन्तम् अत्र अस्मिन् सूत्रे साक्षात् निपातनमेव अस्ति भगिनि अतः सूत्रार्थः किमपि नास्ति राजसूयः सूर्यः मृषोद्यः रुच्यः कुप्यः कुष्ठपच्यः अव्यत्यः इति एते शब्दाः क्यपि निपात्यन्ते तावदेव तर्हि सप्तम्यन्तं नास्ति अत्र सूत्रे सूत्रे किमपि नास्ति किमपि नास्ति साक्षात् पदानां किमपि नास्ति तर्हि उपपदसमासः इति कथं जानीमः इति चेत् तत्र क्रियापदं दृश्यते खलु राज्ञा श्रूयते इत्यादिकं तेन उपपदसमासः इति अवगन्तुं शक्यते अस्तु तर्हि अत्र कोऽपि संशयः अस्ति नै उपपद इति किमपि नास्ति वा भगिनि न भगिनि नै उपपदम् इति किमपि नास्ति अस्तु अग्रिमसूत्रं स्वीकुर्मः किम् उषा भगिनी पठति वा अस्तु भगिनि पदो स्वौ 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 स्वैः स्वैरि बाह्यापक्ष्येषु च पुनरेकवारं पदा स्वैरि बाह्यापक्ष्येषु च अस्तु पदे स्थाने अस्वैरिणी परतन्त्रे पदे इत्युक्ते स्थाने अस्वैरिणी इत्युक्ते परतन्त्रे बाह्यायां बहिर्भागे पक्ष्ये सम्बद्धे पक्ष्ये च अर्थे न श्रूयते भगिनि पुनः वदतु ओके पदे इति स्थाने अस्वैरिणी इति परतन्त्रे बाह्यायां बहिर्भागे पक्ष्ये इति सम्बद्धे पक्षे सो पदे अस्वैरिणी बाह्यायां पक्षे च अर्थे ग्रह धातोः क्यप् प्रत्ययः भवति पदे तावत् प्रगृह्यं पदं यस्य प्रगृह्य संज्ञा विहिता अस्तु यस्य प्रगृह्य संज्ञा विहिता अवगृह्यं पदं यस्य अवग्रहः क्रियते कुत्र अस्ति अवगृह्यं पदम् ओके ग्रह धातोः ओके पदे तावत् प्रगृह्यं पदम् ओके यस्य प्रगृह्य संज्ञा विहिता अवगृहं पदं यस्य अवग्रहः क्रियते अस्वैरी इति परतन्त्रः गृह्यकाः डिपेण्डेण्ट् गृह्यकाः शुकाः इमे अस्तु गृहीतकाः इत्यर्थः गृहीतकाः इत्यर्थः बाह्यायां ग्रामगृह्या सेना आर्मी स्टेशन्ड औट्सैड् द विलेज् नगरगृह्या सेना ग्रामनगराभ्यां बहिर्भूते इति अर्थः अस्तु निर्देशान् यत्र न भवति स्त्रीलिङ्गनिर्देशान् यत्र न भवति पक्षे पवः पक्ष्यः that which belongs to or exists निर्देशात् अन्यत्र न भवति इति स्त्रीलिङ्गनिर्देशात् अन्यत्र न भवति पक्षे भवः पक्ष्यः that which belongs to or exists on a side अथवा function भगिनी भवती कुत्र गतवती न श्रूयते सम्यक्तया अहम् आश्रमे अस्मि भगिनी I don't know if श्रूयते भगिनी अस्माकं कृते तु सम्यगेव अस्ति तस्याः ध्वनिः एवं वा तत्र कुत्रचित् बहिः दूरम् अस्ति इति भाति
क्षम्यतां पुनरेकवारं पठामि भगिनि स्त्रीलिङ्गनिर्देशात् अन्यत्र न भवति इति धन्यवादः भगिनि पक्षे भवः पक्ष्यः that which belongs to or exists on a side अथवा faction vasudeva grihyaha those siding with Krishna or Vasudeva arjuna grihyaha okay vasudeva grihyaha those siding with Krishna or Vasudeva arjuna grihyaha okay tada eva tat pakshaashruta ityartah okay tat pakshaashruta ityartah grah dhatoh krute kyap pratyayah vidiyate upapate sati iti upapate sati so purvam subantam upapate sati grah dhatoh krute kyap pratyayah vidiyate dhatoh kim iti chet dhatu grah eva पद इति स्थाने पद स्थाने अस्वैरिणी परतन्त्रे सूत्रम् अस्ति पद अस्वैरिणी देन् बाह्य पक्षेषु च गृह धातु इति कथम् अस्ति इति गिवन् ग्रह धातोः ग्रह इति एक्चुअली गृह धातु खलु गृह सो बाह्य पदे स्थाने अस्वैरिणी इत्युक्ते परतन्त्रे बाह्यायां बहिर्भागे पक्षे इत्युक्ते सम्बद्धे च अर्थे गृह धातोः क्यप् प्रत्ययः भवति ओके पदे तावत् इत्युक्ते प्रगृह्यं पदं सो प्रगृह्यं पदे तावत् प्रगृह्यं गृह धातु पदे तावत् इति अस्ति चेत् प्र इति अस्ति वा प्रगृह्यं पदं यस्य प्रगृह्य संज्ञा वयं दृष्टवन्तः प्रगृह्य संज्ञा ईदूते द्विवचनं प्रगृह्यं समथिङ्ग् लैक् देट् खलु भगिनि प्रगृह्यं पदं यस्य प्रगृह्य संज्ञा विहिता तत्र सन्धि नास्ति इति प्रगृह्य पदं यस्य प्रगृह्य संज्ञा विहिता ओके पदे तावत् इत्युक्ते प्रगृह्यं पदं गृह इति धातोः गृह धातोः कृते क्यप् प्रत्ययः इत्यनेन अपि च पूर्वपदं पदे इति प्र इति आयाति वा इति न जानामि पदे तावत् प्रगृह्यम् इति आयाति प्रगृह्यम् इति यस्य प्रगृह्य संज्ञा विहिता ओके अवगृह्यं पदं यस्य अवग्रहः क्रियते अवग्रहचिह्नम् अवगृह्यं यस्य अवग्रहः क्रियते ओके प्रगृह्यम् अवग्रहः सो प्रगृह्यं पदं ओके देन् अवग्रहः अनन्तरं नेक्स्ट् अस्ति गृह्यकाः अवग्रहं पदं यस्य अवग्रहः कृते अस्वैरी परतन्त्रः सो गृह्यकाः अस्वैरी इत्युक्ते परतन्त्रे इति दत्तं तत्र अस्वैरी इति गृह धातोः कृते अत्र न उदाहरणं न दृश्यते गृह्यकाः द डिपेण्डेण्ट् गृह्यकाः शुकाः इमे गृहीतकाः इत्यर्थे ओके गृहीतकाः इत्यर्थे डिपेण्डेण्ट् गृह्यकाः सो गृह्यकाः शुकाः इमे सो दीस् पेरट्स् आर् इन्सैड् सम्थिङ्ग् बाह्यायां ग्रामगृह्या सेना so बाह्यायां ग्रामगृह्या सेना आर्मी स्टेशन् outside the village नगरगृह्या सेना एतदपि गृह धातोः कृते उपपद समासः क्रियते निपातनम् एव वा भगिनि निपातनं नास्ति अत्र पश्यतु कृते अत्र पश्यतु गृहधातुतः सुबन्ते उपपदे उपसर्गः वा यत्किमपि भवतु सुबन्ते उपपदे
ग्रहधातोः धातुतः क्यप् प्रत्ययस्य भवति यदा तस्य विशेषः अर्थः भवति यथा पदे इति अर्थः अस्वैरी इति अर्थः अस्वैरिणी इति अर्थः बाह्यायाम् इति अर्थः पक्ष्ये इति अर्थः एतेषु अर्थेषु ग्रहधातुतः क्यप् प्रत्ययः भवति सुबन्ते उपपदे तत्र प्रगृह्यम् इति यत् पदम् अस्ति तद् पदं प्र इति उपपदे उपसर्गे ग्रहधातुतः क्यप् प्रत्ययं यदा कुर्मः तदानीं प्रगृह्यम् इति यद् पदं लब्धं तत्तु वस्तुतः संज्ञापदमस्ति प्रगृह्यं प्रगृह्यसंज्ञा एवम् अवगृह्यम् इत्युक्ते पदे इत्यस्मिन् अर्थे पदं प्रगृह्यम् इति पदम् अवगृह्यम् इति पदं तस्मिन् अर्थे क्यप् प्रत्ययस्य विधानम् अनन्तरम् अस्वैरी इत्युक्ते परतन्त्रः अन्यम् आश्रित्य यदा भवति यथा गृह्यकः इति शब्दः गृह्यकः इति शब्दात् गृह्यकः इति तत्र तु किमस्ति क्यप् प्रत्ययः अस्ति परन्तु सुबन्तम् उपपदं नास्ति कुत्रचित् सुबन्तम् उपपदं कुत्रचित् नास्ति गृह्यकाः शुकाः अथवा गृहीतकाः इत्यर्थः परतन्त्रः इत्यर्थः परतन्त्रः अनन्तरं बाह्यायाम् इत्युक्ते बहिर्भूतः ग्रामगृह्या सेना इत्युक्ते या सेना ग्रामात् बहिः गृह्यः इति बहिर्भूतः इति अर्थः ग्रामात् बहिः नगरगृह्या सेना नगरात् बहिः ओके अस्तु भगिनि एते शब्दाः पक्षे भवः एकक्षणं भगिनि पक्षे भवः पक्ष्यः कस्यचित् पक्षे वर्तते वासुदेवगृह्याः मीन् नाम तत्र वासुदेवस्य पक्षे ये सन्ति वासुदेवगृह्याः अर्जुनगृह्याः इत्युक्ते अर्जुनस्य पक्षे ये सन्ति अत्र नगरगृह्या ग्रामगृह्या इति तत्र स्त्रीलिङ्गे अस्ति खलु नगरगृह्या ग्रामगृह्या स्त्रीलिङ्गनिर्देशात् अन्यत्र न भवति स्त्रीलिङ्गनिर्देशात् केवलम् अत्र एव भवति ग्रामगृह्या नगरगृह्या इति अत्र एव भवति अन्यत्र न भवति प्रगृह्यं पदं तत्र नपुंसकलिङ्गम् अवग्रहः इति अवग्रहः क्रियते सो अवगृह्यम् इति अस्तु अत्र अनुपसर्गे इति अवग्रहः इति अर्थः अवग्रह्यं पदं नाम यस्य अवग्रहचिह्नः वर्तते अवग्रहचिह्नः वर्तते तादृशपदम् अवगृह्यं पदम् यस्य प्रगृह्यसंज्ञा वर्तते तत् पदं प्रगृह्यं पदम् ओके अस्तु कुत्र अनुपसर्गे इति मया गन्तव्यं भवति किम् अत्र तु अनुपसर्गे इति नास्ति इत्यस्य अनुवर्तनं नास्ति अत्र पूर्वस्मिन् सूत्रे अपि नासीत् अस्तु अस्तु अत्र साक्षात् उपपदे इत्यस्य उल्लेखः किमपि नास्ति परन्तु वयं द्रष्टुं शक्नुमः उपपदं तु अस्ति एव प्र इति अस्ति खलु अव इति अस्ति खलु नगर इति अस्ति खलु वासुदेव इति अस्ति खलु परन्तु गृह्यका इत्यत्र नास्ति अतः उपपदम् अस्ति वा नास्ति वा इति केषुचित् स्थलेषु भवति अस्तु अत्र मया स्थगनीयं भवन्तः अग्रे चर्चयितुं शक्नुवन्ति इदानीं मया गन्तव्यं क्षम्यताम् अस्तु अहम् इदानीम् अत्र स्थगनं करोमि भवन्तः चर्चां कर्तुम् इच्छन्ति चेत् कुर्वन्तु धन्यवादः भगिनी धन्यवादः भगिनी गृह्यक इत्यत्र किं भवति At that time I couldn't see the right hand side. Now I can see the right hand side. Okay. Pade tavat
पदे तावत् प्रगृह्यं पदं यस्य प्रगृह्यसंज्ञा विहिता ओके अपगृह्यं पदं तदेव अत्रापि अस्ति ओके ओके सो कुत्रचित् गृह्धातोः कृते उपपदे सति इति अस्ति कुत्र भगिनी उक्तवती नास्ति इति गृह्यकाः अनुग्रहाः अस्वैरी इति अर्थे अस्वैरी इत्युक्ते डिपेण्डेण्ट् इति अर्थे परतन्त्रः तत्र गृह्यकाः शुकाः तत्र गृह्यकाः परतन्त्रे इत्युक्ते डिपेण्डेण्ट् वि कुड सी बट द स्वैरी is the meaning in vairi we say generally the enemy right aswairi then swa iti asti khalu swa aswairi if you are able to do things on your own then you are a swairi aswairi you need then dependent on others okay others because I was thinking only the vairi where the enemy here okay swairi okay स्वैरिणी पदे तावत् प्रगृह्यम् अस्वैरी परतन्त्रः अस्तु बाह्यायां नगरगृह्या सेना ग्रामगृह्या सेना वासुदेवगृह्याः या अर्जुनगृह्याः those seem to be easy एतत् करपत्रं कुत्र अस्ति अस्माकं वेब्सैट् मध्ये जानाति वा 3b तत्पुरुषः shall I post it in the chat ग्रूप् मध्ये स्थापयतु भगिनि वाट्सप् ग्रूप् मध्ये स्थापयतु नो चेत् तत्र स्थापयतु फण्डमेण्टल् प्रश्न भगिनी अनुपसर्गे कथम् अवगतं न उपसर्ग ऐ नो कथं सूत्रे किं पदम् अनुपसर्गः इति अनुवृत्ति नास्ति इति उक्तवती अतः उपसर्ग इति अनुवृत्ति अत्र नास्ति it has stopped somewhere earlier itself somewhere even before the previous sutra api anupasarga iti nasti previous sutram kim asit that long one rajasuya rajasuya suryam rishodya ruchya kupya krishtapachya vyathyah आं सत्यं तत्रापि अनुपसर्गे इति नास्ति अनुपसर्गे इति प्रायः हनस्त च तत्र अस्ति हनस्त च इति एव अन्तिमं सूत्रं यत्र अनुपसर्गे इत्यस्य अनुवृत्तिः तद् अनन्तरम् एति स्तुषा स्वृद्रि जुषः क्यप् तत्र अनुपसर्गे इति नास्ति अष्टाध्याय्याम् एट्लीस्ट् नास्ति from 100th sutra to 108th sutra yeah that's what I'm on anupasarge up to 105 106 on not na hanastacha paryantam hanastacha kim bagini 108 पर्यन्तम् अनुपसर्गे
भगिनी एतत् करपत्रं 14 समासः इत्यत्र 03B इति अस्ति वा? अत्र चाट् मध्ये दृष्टवती वा? 14 भगिनी आम् 3B वा? तत्र तत्पुरुष नै प्रभृतयः इति उक्तं खलु तदेव वा? आं भगिनि तत्रैव अस्ति वा? अन्ते तत्र she had given a link for this from the left hand column. तत्र अन्ते एतत् अस्ति वा? 3B आं सत्यं तत्पुरुषसमासः उपपदसमासः 03B इति अस्ति 3B अत्र बिगिनिङ्ग् एव अस्ति वा? न बिगिनिङ्ग् एव अस्ति धातोः अनन्तरं धातोः keep coming down there it is there तृतीयाध्याये येषु सूत्रेषु उपपदसंज्ञां then there is a table alva उपपदसमासः कथं ज्ञातव्यः इति अस्ति अनन्तरं टेबल अस्ति huge table my god mostly we just need to know this by heart that's all अत्र सर्वत्र कुसमासः गतिसमासः प्रादिसमासः न भगिनि 3B B for boy 3B 3A1 and then 03B you are looking for it in the table 03B तदेव तत्पुरुष समासः नै प्रभृतयः तत्रैव अस्ति भगिनि तत्र लिङ्क् अस्ति पश्यतु अन्ते she is given one link if you press that link you get this तस्मिन् करपत्रे भिन्न लिङ्क् अस्ति वा अन्ते एव 108 क्षम्यतां कुत्र अस्ति अन्ते लिङ्क् wait I am also looking अत्र उपपदमतिङ् इत्यस्य किम् अमैवाव्ययेन तत् सूत्रात् पूर्वं 03B तत्पुरुषसमासः उपपदसमासः इति तदेव वा? लिङ्क् अस्ति खलु अनन्तरं अमैवाव्ययेन just before that I think there तदेव वा? अस्तु प्राप्तं अस्तु धन्यवादः विजयलक्ष्मी भगिनी सर्वेषां धन्यवादः समापयामः वा समापयामः अत्र एकक्षणम् अस्मिन् सूत्रे पद अस्वैरी बाह्य पक्ष्य चत्वारि अर्थाः पदार्थे पदे इति अर्थाः अस्वैरिणी इति परतन्त्रे इत्युक्ते इण्डिपेण्डेण्ट् इति अस्ति खलु स्वातन्त्र्यम् इत्युक्ते इण्डिपेण्डेण्ट् परतन्त्रम् इस् वेन् यु आर् डिपेण्डेण्ट् अस्तु पराधीनः अधीनः परस्य अधीनः अस्तु अपि च बाह्यार्थ इति उक्तम् अपि च पक्ष इत्यर्थे पद इत्यस्य अर्थे अत्र प्रगृह्यम् इति पदार्थ इति संज्ञा यदा भवति इति अर्थः अवगृह्यम् इति यदा भवति तदा इति अर्थः खलु तत्र तु सम्यक् अस्ति प्रगृह्य अवगृह्य गृह्य स्वैरिणी इत्यस्मिन् अर्थे गृह्यकाः स्वैरी गृह्यकाः शुकाः इमे इत्युक्ते एते शुकाः गृह्यकाः इति वदनात् दे आर् वेरि डिपेण्डेण्ट् इति अर्थे स्यात् गृह्यकाः शुकाः इति तत्र समासः नास्ति वा उपपदसमासः अस्ति वा नास्ति वा
गृह्य इति एव पूर्वपदं खलु पूर्वपदं देन् इट् डजन्ट् लुक् क्यप् ग्रह धातु क्यप् प्रत्ययः उपपदे अत्र समस्तपदं न दृश्यते इति वा द्रष्टव्यं गृह्यकाः शुकाः तत्र कुत्र समासः तत्र अर्थः एव दत्तमस्ति प्रायः अत्र समस्तपदं न दत्तम् उपपदे ग्रामगृह्या सेना तद् ओके सम्यक् अस्ति नगरगृह्या सेना तदपि वासुदेवगृह्याः परन्तु गृह्यकाः शुकाः तत्र समासः शुकगृह्याः इति किमपि समस्तपदमस्ति वा इति द्रष्टव्यम् शुकगृह्याः अस्तु स्थगयामः अत्र विरमामि वासुदेवगृह्याः अर्जुनगृह्याः दट् इस् दि पक्ष यथा वासुदेवगृह्याः तद्वत् शुकगृह्याः किमपि अस्ति वा इति द्रष्टव्यम् अग्रिमसप्ताहे पृच्छामः धन्यवादः विरमामि अग्रिमे सप्ताहे मिलामः आं भगिनि धन्यवादः भगिनि नमस्कारः धन्यवादः